शनैश्चर कवचम्। चतुर्भुजं शनिं देवं चापतूणीकृपानखैः सहितं वरदं भीमदंष्ट्रं नीलोत्पलाकृतिम् नीलमाल्यानुलेपं च नीलरत्नैरलङ्कृतम् ज्वालोर्ध्वमकुटाभासं नीलकृत्तरथान्वितम् मेरुं प्रदक्षिणं यान्तं सर्वलोकभयावहम् कृष्णाम्बरधरं देवं द्विभुजं गृध्रसंस्थितम् सर्वपीडाहरं नृणां ध्यायेद्ग्रहगणोत्तमम् शनैश्चरः शिरो रक्षेत् मुखं भक्तार्तिनाशनः कर्णो कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाङ्गो नासिकां रक्षेत् कण्ठं मे शितिकण्ठकः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभः पातु मे हृदयं कृष्णः कुक्षिं शुष्कोदरस्तथा कटिं मे विकटः पातु ऊरू मे घोररूपवान् जानुनी पातु मे दीर्घो जङ्घे मे मङ्गलप्रदः गुल्फौ गुणकरः पातु पादौ मे पङ्गुपादकः सर्वाणि च ममाङ्गानि पातु भास्करनन्दनः य इदं कवचं दिव्यं सर्वपीडाहरं नृणाम् पठति श्रद्धया युक्तः सर्वान् कामानवाप्नुयात्।